अथ श्रीबोधिचर्यावतारे बोधिचित्तानुशंसो नाम प्रथमः परिच्छेदः ॐ नमो बुद्धाय सुगतान् ससुतान् सधर्मकायान् प्रणिपत्यादरतोऽखिलां स वन्द्यान् सुगतात्मजसंवरावतारम् कथयिष्यामि यथागमं समासात् न हि किञ्चिदपूर्वमत्र वाच्यं न च सङ्ग्रन्थनकौशलं ममास्ति अत एव न मे परार्थचिन्ता स्वमनोवासयितुं कृतमयेदं मम तावदनेन कुशलं भावयितुं प्रसादवेगः अथ मत्समधातुरेव पश्येत् अपरोप्येन मतोऽपि सार्थकोऽयं क्षणसम्पदीयं सुदुर्लभा प्रतिलब्धा पुरुषार्थसाधनी यदि नात्र विचिन्त्यते हि तं पुनरप्ये समागमः कुतः रात्रौ यथा मेघघनान्धकारे विद्युत्क्षणं दर्शयति प्रकाशं बुद्धानुभावेन तथा लोकस्य पुण्ये सुमतिः क्षणं स्यात् शुभं दुर्बलमेव नित्यं बलं तु पापस्य महत् सुघोरम् तज्जीयते नेन शुभेन केन सम्बोधिचित्तं यदि यदिना मनः स्यात् कल्पा नल्पान् प्रविचिन्तयद्भिर्दृष्टं मुनिन्द्रैर्हितमेतदेव यतः सुखेनैव सुखं प्रवृद्धम् उत्प्लावयत्यप्रमृताञ्जनौघान् भवदुःखसतानि तर्तु कामयि रपि सत्त्वव्यसनानि बहुसौख्यशतानि